స్టార్ట్. అందరికీ నమస్కారం. నా పేరు ఎమాన్య రెడ్డి. నా నాన్న పేరు అశోక్ రెడ్డి. నా అమ్మ పేరు శైలజ. ఆ, ఇవాళ నేను సారీ నేను సెవెంత్ గ్రేడ్ ఇండస్ యూనివర్సల్ స్కూల్లో చదువుకుంటున్నాను. ఇవాళ నేను భగవద్గీతలో 10th చాప్టర్ చెప్పబోతున్నాను. ఓం శ్రీ పరమాత్మనే నమః. అథ దశమోऽధ్యాయः విభూతియోగः. శ్రీభగవానువాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమానాయ క్ష్యామి హితకామ్యయ న మే విదుస్సురగణాః ప్రభవన్న మహర్షయः అహమాదేహి దేవానాం మహర్షీణాం చ నారదः यो मामजमनादिं च बुद्धिलोकमहेश्वरम् असम्मूढस्य मर्त्येषु सर्वपापैस्प्रमुच्यते बुद्धेर्ज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावः भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावा भूतानां मत्त एव पृथग्विधाः मच्चित्ता महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाताः येषां लोका इमाः प्रजाः एतां विभूतिं योगं च मयो वेत्ति तत्त्वतः सोऽविकम्पेन योगेन उच्यते नात्र संशयः अहं सर्वस्य प्रभवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां तथा भावसमन्विताः मच्चित्ता मद्गतप्राणाः बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं तदा ददामि बुद्धियोगन्तं येन मां वयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयामि आत्मभावस्थः ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं दिदेवमजं विभुम् आहुस्त्वामुषयः सर्वे देवर्षेणारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यम्मां वदिसि केशव नाशयाम्यात्मभावस्थः ज्ञानदीपेन सॉरी सर्वमेतदृतं मन्ये यन्मां वदिसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवाः स्वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम देव भूतभावनभूतेश देवदेव जगत्पते वक्तुमर्हस्य शेषेण व्याह्यात्मविभूतयः प्राधान्यतः कुरुश्रे सॉरी वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् मां स्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगिन् त्वां सदा परिचिन्तयन् యోగం భూయ రావాలి, యోగం కాదు. యోగిన్ కాదు, యోగం. విస్తరేణాత్మనో యోగం. సారీ विस्तरेणात्मनो योगं त्वां सदा सारी विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तेः शृण्वतो नास्ति मे मृतम् श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूताशये स्थितः अहमादिश्च मध्यं च भूतानामन्त एव च आदित्यानामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचे मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि तेषो यक्षरक्षसां वसूनां पावकश्चास्मि ऋषिखरिणामहं पुरोधसां च मुख्यं मां विधि पार्थ बृहस्पतिं प्रेणानीनामहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्म्येकमक्षरं सेन सॉरी गिरामस्म्येकमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैः श्रवसमश्वानां
विद्धि माममृतोद्भवम् ऐरावतं गजेन्द्राणां प्राणाञ्चन राघिपम् आयुधानामहं वज्रं धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वरुणो यादसामहम् अनन्तश्चास्मि नागानां वरुणो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहं प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहम् वैनतेयश्च पक्षिणां पवनः पवतामस्मि रामः शस्त्रभृतामहं झसानां मकरश्चास्मि स्रोतसामस्मि जाह्नवी सर्गाणामादिरन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादः प्रवदतामहम् अक्षराणामकारोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालः धाताहं विश्वतो मुखः मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्तिश्रीवाक्च नारीणां स्मृते मेधा धृतिः क्षमा बृहत्साम तथा साम्नां गायत्री छन्दसामहं मासानां मार्गशीर्षोऽहं ऋतूनां कुसुमाकरः न द्यूतं झलयतामस्मि तेजस्तेजस्विनामहं यज्ञानां सॉरी द्यूतं झलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्ववतामहम् उरुष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनामप्यहं व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि विरश्मि जिगीषतां मौनं चैवास्मि गुह्यानां ज्ञानविज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यत् स्यात् मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां नान्तोऽस्ति मम दिव्यानां भूतीनां भूतीनां परन्तप नान्तोऽस्ति मम दिव्यानां भूतीनां परन्तप एष तूद्देशतः प्रोक्तः भूते विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तव अर्जुन किं किं ज्ञातेन तव अर्जुन विष्टभ्याहमिदं कृत्स्नम् कांक्षेण स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः ఆన్య ఆన్య లాగా చెప్పలేదు. ఆన్య ఇలా కాదు చెప్పడం. ఆన్య రిపీట్ ఇన్నిసార్లు తీసుకోదు అస్సలు. 14 to 18 రిపీట్ తీసుకున్నావు. చాలా చోట్ల అక్కడక్కడ శ్లోకాన్ని రిపీట్ చేస్తూనే ఉన్నావు. ఆన్య ఇలా ఎక్స్పెక్టేషన్స్ పెట్టుకోం కదా. ఆన్య అంటే ఇలా కాదు కదా. నెక్స్ట్ టైం బాగా చెప్పాలి ఆన్య, సరేనా? ఇది ఇంకా ప్రాక్టీస్ చేయాలంటారు. సరేమ్మా, ఓకే, సరే. జై గురుదత్త ఆన్య. నెక్స్ట్ టైం ఇంకా